स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। यद्दारु ब्रह्ममूर्तिः प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्षं भवजलतरणिः सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनिमित्तं श्रीपतिर्वैष्णवानां शैवानां भैरवाख्यं पशुपतिरिति जासाग्रतत्त्वो च शक्तिः बौद्धानां बुद्धरूपं ऋषभजति वरं जैन सिद्धान्तसारं शादेवं पातु नित्यं कलिकुलगुहरं श्रीनीलशैलाधिनाथं। चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोकनाः जगन्नाथो लोकनाथो नीलाद्रीशः परो हरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः। अम्बुपाणिः चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रभूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः। कदाचित् काळन्दी तटविपिन सङ्गीतकरवो मुदाभीरी नारी वदन कमलास्वाद मधुपः रमः सम्भ्रो ब्रह्मा मरपति गणेर्सार्चितपदो जगन्नाथ स्वामी नयन पथगामी भवतु मे। भुजे साव्ये वेणु शिरसि शिखि पीछं कटितटे दुकूलं नेत्रं ते सहचर कटाक्षं विदधते। सदा श्रीमद्वृन्दावनवसति लीला परिचयश्वरधो प्रसुतां तस्य शाखां गुण प्रवृद्धां विषयो प्रवालः अथाश्य मूलाः ननुषन्ततानि कर्मानुबन्धीनि मनुष्यलोके रूपमस्येह ततोपलभ्यते नन्तो न चार्दी न च सम्प्रतिष्ठा। स्वास्थमेनं सविरूढमूलं मसङ्गशस्त्रेण दृढेन छित्त्वा। नूतनाम्बो धरचारुमूर्ति हे कुन्ती पञ्च तनया वहन्ति हे विप्रदामोदर। मुक्तिदाता निराश्रय मां जगदीश रक्ष्य निराश्रय मां जगदीश रक्ष्य निराश्रय मां जगदीश रक्ष्य। क्षीराब्धिजावल्लभ वासुदेव ब्रह्माण्डकारी प्रणताम्बुजार्कः हे द्रौपदी दुःख समीर सर्प हे द्रौपदी दुःख समीर सर्प निराश्रय मां जगदीश रक्ष्य निराश्रय मां जगदीश रक्ष्य निराश्रय मां जगदीश रक्ष्य।